संस्कृते संस्कृतिर्ज्ञेया संस्कृते सकलाः कलाः संस्कृते सकलं ज्ञानं संस्कृते किन्न विद्यते। प्रियाः सुरभारती समुपासकाः श्रोतारः, वसंत पंचमी गणतंत्र दिवसयोः जगन्मातृ राष्ट्रमातृ उत्सवयोः हर्षात्मिकी वेलायाम् एतस्यां सुरभारती राष्ट्रमातृभाषा रसास्वादन समुपासकानां समेषां श्रोतृमित्राणाम् एतस्मिन् ज्ञानगंगा प्रवाहात्मके संस्कृत साप्ताहिकी इति कार्यक्रमे अहं सुरेश चंद्र शर्मा हृदयान्तस्थभावेन प्रणाम प्रणति पूर्वकाभिनन्दन वचोभिश्च स्वागतं व्याहरामि। मित्राणि, कार्यक्रम प्रवाह क्रमे सर्वप्रथमं संस्कृतानंत ब्रह्मांड सागर सौंदर्य पानाय सुभाषितम् इति प्रभागेन सह समुपस्थितोऽस्ति मम सहयोगी पुनीतः त्रिपाठी। वेदाध्यायी धर्मपरः कुले जातो मनस्विनी स्थविरेषु स योक्तव्यो राजभिर्धर्मचारिभिः। अर्थात जो वेद का अध्ययन करने वाला धर्म पारायण और कुलीन हो, उस राजर्षि की गणना धर्मात्मा पुरुषों को वृद्धों में करनी चाहिए। भले ही वह आयु में छोटा हो तो भी उसका वृद्ध पुरुष के समान आदर करना चाहिए। अहो दिव्यम अद्भुतम, धन्यवादाः त्रिपाठी मित्र महोदयाः। प्रियाः, कार्यक्रमः एषः स्वीय सौरभ सुगंधी रूपात्मकेन प्रसंग प्रभागेन अस्मान् सर्वान् सदैव सुगन्धीकरोति। वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां वाग्देव्याः मातुः सरस्वत्याः स्तुति परात्मकाय प्रसंग प्रभागाय अत्र प्रार्थ्यते मम सहयोगिनी निधि झा। या कुन्देन्दु तुषारहार धवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युत शङ्कर प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। दिव्यानंद रसात्मक प्रसंग प्रवाहेण वयं चित्तानन्दीभूताः खलु। धन्यवादाः भवत्यै। मित्राणि, जगति प्रतिदिनं प्रतिनिमेषे च विभिन्नेषु क्षेत्रेषु राष्ट्रिय अन्ताराष्ट्रिय परिप्रेक्ष्ये च नैकाः घटनाः दरीदृश्यन्ते। तत्र प्रमुख घटनानां वर्णनाय अत्र प्रार्थ्यते मम सहयोगिनी मुदिता। अमेरिकायाः राष्ट्रपतिः डोनाल्ड ट्रम्पः दावोसः इत्यत्र विश्वार्थिक मञ्चस्य अवधौ प्रधानमन्त्रिणः नरेन्द्र मोदिनः प्रशंसाम् अकरोत्। तेन विश्वसितं यत् भारत अमेरिका देशयोः मध्ये व्यापार सन्धिः अवश्यं भविष्यति। केन्द्रीय गृह सहकारिता मन्त्री अमित शाहः गुरुवासरे उत्तराखण्डस्य हरिद्वार जनपदे गायत्री परिवारेण आयोजितं शताब्दी समारोहं सम्बोधितवान्। तेनोक्तं यत् हरिद्वारम् एकं पवित्रं कुम्भक्षेत्रं वर्तते। इदं हि सप्तर्षीणां तपोभूमि रूपेण ज्ञायते। संजय लोचन रूपात्मकाय वार्ता विवरणाय धन्यवादाः भवत्यै। प्रियाः श्रोतारः, सम्प्रति पर्यायो वर्तते विदुषां साक्षात्कारस्य साप्ताहिक्याः ज्ञान विज्ञान प्रभागस्य एतस्मिन् अंके संस्कृत वाङ्मयस्य मणिरत्नभूताः मूर्धन्य मनीषी अरविन्द रामायणस्य प्रणेता डॉक्टर अरविन्द तिवारी वर्यः समुपस्थितः। अमुना साकं संवादं साधयति मम सहयोगी डॉक्टर युवराज भट्टराई। प्रस्तूयते तावत् श्रवण सुभगः साक्षात्कारः भवतां मनोमोदाय। नमो नमः प्रिय श्रोतारः। अद्य नवदिल्ली विश्व पुस्तक मेलकस्य लेखकमञ्चे साहित्यिकम् अनुष्ठानमनुष्ठाय साक्षात् अस्माभिः सह स्टुडियो मध्ये उपस्थितः अस्ति साहित्य अकादम्याः बालसाहित्य पुरस्कारेण अलङ्कृतः वरिष्ठः प्रतिष्ठितश्च संस्कृत वाङ्मयस्य मूर्धन्य मनीषी लेखकश्च डॉक्टर अरविन्द कुमार तिवारी वर्यः।
अत्र भवता सह साहित्यिकं चर्चा विधानम् अस्माकं परमं सौभाग्यम्। भवतः हार्दिकं स्वागतं करोमि अरविन्द महोदय। धन्यवादः। अस्तु तिवारीवर्य, सर्वादौ ज्ञातुमिह यत् अद्यतने सामाजिक सांस्कृतिक वैश्विक परिप्रेक्ष्ये संस्कृत साहित्यस्य भूमिकां कथं पश्यति भवान्? मित्रमणे युवराज, भवान् तु जानात्येव संस्कृत साहित्यम् अस्माकं देशस्य अमूल्यः निधिः वर्तते। एवं साहित्यं समाजात् पृथक् तु भवितुम् अर्हति एव न। एवं समाजस्य प्रत्येकमपि रूपम् अस्माकं संस्कृत साहित्ये आदिकालेऽपि चिह्नितं चित्रितम् इदानीमपि चित्रीक्रियमाणं वर्तते। सत्यं। सामाजिकं परिदृश्यम्, आध्यात्मिकं परिदृश्यम्, किञ्च भौगोलिकं परिदृश्यम्, एतत् सर्वमपि अधुनापि सर्वैः कविभिः लिख्यमानमस्ति। संस्कृतेन समाजस्य उपकारः अपि क्रियमाणः विलोक्यते। एवं सत्यमाह भवान् अत्र मानव चेतनां जागरयति इति। आमां सत्यम्। अस्तु अरविन्द महोदय, अद्य संस्कृत साहित्यं भवान् कथं पश्यति? एतत् साहित्यं संक्रमणकाले अस्ति उत नवचेतनया सह अग्रे गच्छति? किमस्ति लेखकत्वेन भवतः अभिमतम्? इदानीं तु संस्कृत साहित्यस्य नवीनः उदयः इव सञ्जातः वर्तते। एवं मन्ये संक्रमणकालः प्रतीयते, किन्तु अस्माकं नव्याः रचनाकाराः एतावन्तः समुद्भूताः सन्ति येषां लेखन्या इदानीं सर्वत्रापि संस्कृतस्य नवयुगोदयः एव दृश्यमानः वर्तते। अतः संस्कृतस्य उत्थानकालः अयं मन्तव्यः। एवं अस्तु, मन्ये भवत्मतानुसारेण संस्कृतम् अधुना विकासपथे गच्छति। आमां सर्वत्र विकासपथे। भवन्तः पश्यन्तु न, रेलयात्रां कुर्मः वयं, तत्र अस्माकं विष्टरादिकं प्राप्यते, आवरणेऽपि लिखितमस्ति संस्कृते किमपि। ओ एवं एवं अस्तु महोदय। अस्माकं मेट्रो कार्ड् भवति, तत्रापि वसुधैव कुटुम्बकं विलोक्यते। एवं किं किं न पश्यामः, संस्कृतोदयः तु वर्तते एव, बीजत्वेन वर्तते। अस्तु महोदय, एवं संस्कृत हिन्दी भाषयोः विषये वदामः अथवा संस्कृतस्य भारतीय भाषाणां सम्बन्धविषये आधुनिके साहित्ये संस्कृतं कीदृशं भवान् विलोकयति? भाषीय सम्बन्धविषये अस्मिन् विषये भवतः मन्तव्यं ज्ञातुमिह। अस्माकं गुरुवर्याः आचार्याः यशस्शेषाः वासुदेव द्विवेदी शास्त्रिणः सार्वभौम संस्कृत प्रचार संस्थानद्वारा एतत् तु बहु पूर्वमेव घोषितवन्तः एवं यत् भारतीय भाषाभिः सह संस्कृतस्य अकाट्यः एवं सम्बन्धः वर्तते। यथा वा भवान् पश्यतु, ह्यः एव अस्माकं साहित्यिक सम्मेलने मणिपुरस्य एकः कविः आसीत्। एवं एवं मणिपुरम् इति शब्दमेव श्रुत्वा भवन्तः वक्तुं शक्नुवन्ति यत् संस्कृतेन साकम् अस्याः भाषायाः कीदृशः सम्बन्धः। मन्ये भारतीय भाषाणां घनिष्ठः सम्बन्धः। आमां सर्वास्वपि भाषासु एवं संस्कृतस्य दृढयान् सम्बन्धः वर्तते। तथापि भोजपुरी भाषायाः यः सम्बन्धः सर्वाभ्यः अपि भाषाभ्यः पृथक् अधिकतरः सम्बन्धः वर्तते, अधिकतमः। अस्तु अस्तु एवम् अहं ज्ञातुमिहे यत् अधुना सर्वेपि जनाः किमपि नावीन्यं समीहन्ते सर्वत्रैव। तर्हि आधुनिके संस्कृत साहित्ये किं नावीन्यं निधीयते भवादृशैः साहित्यकारैः? अत्र किमस्ति नावीन्यं? सत्यमस्ति, यथा वा अस्माकं महाकवयः कालिदासादयः उक्तवन्तः, पुराणमित्येव न साधु सर्वं न चापि काव्यं नवमित्यवत्यम्। एतद्धिया तु एतद् वक्तुं शक्यते, किन्तु संस्कृतं मूलं वर्तते अस्माकं। तस्मात् मूलात् संस्कृतात् पृथक् नैव गन्तव्यम्। अस्माकम् आचार्यैः या परम्परा संस्थापिता वर्तते तया एव परम्परया सर्वः अपि विधिः आविष्करणपुरस्सरं नवीनीकरणपुरस्सरं आनेतव्यः वर्तते। अनेके अस्माकं संस्कृतस्य विद्वांसः लघुकथारूपेण, लघुप्रहसनरूपेण, लघुकविता प्रस्तुतिरूपेण इदानीम् इमं विधिं दृढीकुर्वन्तः केचन अन्येऽपि सन्ति ये नूतनाः विध स्वीकुर्वन्ति, यथा हाइकु प्रभृतयः। तद्विषये किमपि अस्ति वक्तव्यं भवतः? एवमस्ति यत् अस्माकं यथा वा प्राचीनकाले यथा वृत्तरत्नाकरादिकं पुस्तकं ग्रन्थं वा विलोक्यते, तत्र प्राप्यते एकस्य छन्दसः बहवः भेदाः। अस्तु, आर्यायाः अगणिताः भेदाः। सत्यं सत्यं। तथैव तत्रापि एतेषामपि अन्तर्भावः कर्तुं शक्यते, किन्तु महाकविभिः यः मार्गः आश्रितः, या च छन्दोपरम्परा गृहीता, तयैव परम्परया अस्माभिः गन्तव्यम्। अतएव तु मया काव्यामृतवर्षिणी प्रकाश्यते। पारम्परिकी रचना एव तत्र प्रकाश्यते। भवान् तु जानाति एव, परम्परा अस्माभिः दृढतया अनुसर्तव्या। विना परम्पराम् अग्रे गन्तुं कश्चिदपि शक्तः न। तर्हि भवता एतत् तु प्रोक्तं, परं साम्प्रतिकाः ये साहित्यपाठकाः सन्ति अथवा संस्कृतस्य पाठकाः सन्ति, ते कीदृशं साहित्यम् अपेक्षन्ते, कीदृक् पठन्ति ते? इदानीम् अयं यः कालः वर्तते, सर्वेपि व्यस्ताः सन्ति। सत्यं। कश्चिदपि एवं न वाञ्छति यत् कथा दीर्घा स्यात्, सत्यं, काव्यं दीर्घं स्यात्। एवं
रील रूपेण सूक्ष्मतया सारांशमेव सर्वः जनः पठितुम् अभिलषति। अस्यां परिस्थितौ अस्माकमपि दायित्वमस्ति यत् विस्ताररूपेण न किमपि स्यात्, सूक्ष्मरूपेणापि स्यात्। अतः स्वकीयः भावः स्वकीय भावः संक्षेपेणैव प्रयोक्तव्यः, येन संस्कृतस्य श्रीवृद्धिः स्यात्। तद् जीवनस्पर्शकमपि भवेत् तत्र न? आमामाम्। एवं साहित्यम् एवमेवं यथा वा पञ्चतन्त्रस्य कथाः अपि कालक्रमेण लघुरूपेण प्रस्तुताः। इदानीमपि कथासाहित्ये लघुकथा इति प्रस्तूयन्ते, तत्र अर्धपृष्ठात्मकमेव सर्वं वृत्तान्तजातं भवति। एवं अनुच्छेदात्मकम्। अनुच्छेदात्मकम्। अस्तु, अहं वैयक्तिकमेव खलु एषः प्रश्नः। भवान् साहित्य अकादम्याः बालसाहित्यपुरस्कारेण पुरस्कृताः सन्ति, एवं तु भूरि पुरस्कारैः पुरस्कृता, तथापि अतः संस्कृतिमन्त्रालयस्य एषः अभिन्नः भागः भवति साहित्य अकादमी इति कृत्वा सः पुरस्कारः लेखकं कथं प्रभावितं करोति, तेन लेखकः किम् अनुभवति, तद्विषये किमपि उच्यते? वस्तुतः भवन्तः अपि जानन्त्येव यत् पुरस्कारद्वारा तु कविः अग्रे क्रियते, किन्तु इदानीम् अनेके कवयः ये लब्धपुरस्काराः सुप्ता एव। एवं सत्यं। तेन पुरस्कारेण को लाभः जातः? अतः ये पुरस्कृताः सन्ति तेषां दायित्वं भवति पुनः अग्रे गन्तव्यं, पुरः गन्तव्यम्। एवं। आम्, प्रेरणा तु भवति एव, अवश्यमेव। इदानीं पश्यन्तु भवन्तः, याः संस्थाः पुरस्कारस्य घोषणां कुर्वन्ति तत्र लेखकानां संख्या भूयसी भवति, अनेके ग्रन्थाः प्रदीयन्ते। अतः पुरस्कारेण इयं परम्परा नवीना नास्ति, प्राचीनकालादेव वर्तते। अतः पुरस्कारेण साहित्यवृद्धिः भवत्येव। सत्यम्। अस्तु महोदय, नव्य या युवपीठिका वर्तते, तां युवपीठिकां संस्कृतसाहित्यं प्रति भूरि रूपेण, अत्यधिकरूपेण आकर्षयितुं किं वा आवश्यकं भवान् मनुते? आम्, यथा वा भवताम् अयं प्रश्नः अत्यन्तमेव श्लाघ्यः वर्तते। एवं। अस्माकम् अमरवाणी कवि परिषद विशेष रूपेण अत्र कार्यं करोति। यथा वा रमाकान्त शुक्लगुरुवर्याणां देववाणी परिषद कार्यं कृतवती, इदानीमपि कुर्वती अवलोक्यते। मासान्त कवि समवाय संगोष्ठ्या अस्माकं संस्कृतस्य श्रीवृद्धिः कविभिः क्रियमाणा वर्तते। अतः अनेके नवयुवानः काव्यलेखनद्वारा संस्कृतं प्रति आकृष्टाः भवन्ति। अनेके अस्माकं प्रेरिताः सुकवयः इदानीं यशो लभमानाः अपि दृश्यन्ते इति तु भवन्तः जानन्त्येव। सत्यं सत्यं। भवद्भिः प्रोक्तमेव रील् माध्यमैः अपि अस्माभिः अग्रे कर्तुं शक्यते इति, डिजिटल् माध्यमाः सन्ति। अस्तु, एवं तु या साहित्यसाधना वर्तते सा तपस्या वर्तते। एवं त्वरितरूपेण अस्माभिः गन्तुं न शक्यते, शनैः तत्र यशो लभ्यते। परं नवोदित ये लेखकाः सन्ति तेभ्यः भवतः कः सन्देशः स्यात्? तेभ्यः मम सन्देशः अयमेव वर्तते यत्यपि शनैः पन्थाः शनैः कन्थाः शनैः पर्वतलङ्घनम् एवं धिया काव्यसर्जनां कुर्वन्तु। यैः बहु कृतं महती तपस्या अनुष्ठिता तैः एव यशः कदाचित् समयेन लभ्यते, किन्तु कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफल हेतुर्भूर्मा ते संगोस्त्व कर्मणि इति धिया संस्कृतस्य सेवा करणीया, यशो वाप्तुं नैव संस्कृतस्य सेवनं करणीयमिति अस्माकं सन्देशः। सत्यं सत्यम्। अस्तु, एवं अधुना भवद्भिः प्रोक्तमेव गतवर्षे प्रकाशितानां संस्कृतकृतीनां भवता एका श्रृङ्खला प्रचालिता आसीत्, तेषां ज्ञानार्थं जनजागरणार्थं च समकालिक संस्कृतकृतीनां विषये यत्र चर्चा अनुष्ठीयते तत्र भवद्भिः व्याख्यानं दीयते। ध्येन तत्र या श्रृङ्खला भवद्भिः प्रचालिता तत्र संस्कृत साहित्ये कीदृश्यः प्रवृत्तयः दृश्यन्ते, काः वा प्रवृत्तयः दृश्यन्ते, तद्विशेषेण का वा तत्र दृष्टा, तद्विषये? सत्यं वदन्ति भवन्तः। इदानीम् अस्माकं गतवर्षे याः रचनाः प्रकाशिताः तास्वपि सर्वास्वपि रचनासु एवं विलोक्यते यत् जनाः इदानीं गम्भीरां कथां गम्भीरं काव्यं पठितुं तत्र उत्सुकाः न दृश्यन्ते। अतः प्रहसनद्वारेण एवं याः रचनाः अस्माकं समक्षम् आयान्ति तासामेव रचनानाम् इदानीं समाजे मन्ये यशः वर्तते। अतः कविभिः एवं विधेयं यत् सूक्ष्म मनोरञ्जन धिया प्रहसनस्य लेखनं करणीयं, प्रहसन व्याजेनैव अस्माकं यः सारः सः अपि प्रस्तोतव्यः इति अस्माकं मतमस्ति। अन्यत् समकालिक जीवनबोधः? आमाम्, यथा वा अस्माकं ये ऋषयः आसन्, ये महापुरुषाः आसन्, तेषामपि कथाः लघु लघु कथारूपेण सन्देशरूपेण अस्माकं समाजस्य जीवनबोधाय प्रयोक्तव्याः सन्त्येव। रामं विना यथा वा विना वेदं विना गीतां विना रामायणीं कथां विना कविं कालिदासं भारतं भारतं नहि, एतत् अस्माकं सर्वमपि संस्कृतसाहित्ये
जीवन मूल्यानाम् अभिवृद्धये आवश्यकं वर्तते। सत्यमाह भवान् महोदय, भवतः विचारेषु परम्परायाः आधुनिकताया च सुन्दरः समन्वयः अस्माभिः दृष्टः। स निश्चयेन नवोदित लेखकानां साहित्यानुरागिणां च पथप्रदर्शकः स्यात्। एतदर्थं भवते हार्दिकं धन्यवादं ज्ञापयामि। भवता अमूल्यः समयः अत्र प्रदत्तः, तदर्थं पुनरपि धन्यवादाः। सुकवे, भवतेऽपि हार्दिक धन्यवादार्पणम् अहं करोमि। अस्तु, स्वस्ति, नमो नमः। अरविन्द महोदयेन ख्यापितैः शास्त्र विद्वद्वचोभिः वयं लब्ध ज्ञानानन्दभूताः। तदर्थं धन्यवादाः युवराज मित्र महोदयाः। देवभजनेन देवात्मक कार्यदर्शनेन यथा मनसि आनन्दरसः स्फुटयति, तथैव वाग्वाणी संस्कृत भाषा कार्यक्रमैः आनन्दः मनसि प्रवहति। अत्र क्रमे संस्कृत दिग्दर्शन प्रभागेन सह समुपस्थितः मम सहयोगी डॉक्टर गणेश हेगड़े। गुजरात राज्यस्य वेरावलस्थे श्री सोमनाथ संस्कृत विश्वविद्यालये कुलाधिपस्य गुजरात राज्यपालस्य आचार्य देवव्रत वर्यस्य अध्यक्षतायाम् 18 उपाधिदान समारोहः विगत भौमवासरे भव्यतया सुसम्पन्नः। समारोहेऽस्मिन् श्री हरिप्रसाद यादवराय बोबडेवर्यः श्रीमती एस सरस्वतीबेन जयन्तीलाल भट्ट संस्कृत विद्वान् पुरस्कारेण सभाजितः, यत्र हि शोधछात्रः गणेश हेगड़े शोध विभूषणम् इति ऐषमः श्रेष्ठ पीएचडी महाशोध प्रबन्ध पुरस्कारेण एवं स्वर्गीय मणिशंकर जीवनराम पाण्ड्या पुरस्कारेण च सभाजितः। धन्यवादाः गणेश महोदयाः। वाग्वाणी रसानन्द सम्पोषिताः श्रोतारः, यदि गृहे बालाः मुदिताः तदा निश्चयेन देवाः अपि मुदिताः। अतः सम्प्रति वेला समागता बालवल्लरी प्रभागस्य। प्रभागेऽस्मिन् एकां शिक्षाप्रदां बालकथामेकां समादाय समुपस्थिता मम सहयोगिनी डॉक्टर साधना शर्मा। बालाः, अद्य अस्माकं देशस्य विशेषः दिवसः वर्तते। अद्य राष्ट्रिय मतदाता दिवसः अस्ति। भारतदेशः यदा स्वतन्त्रः जातः तदनन्तरम् एका सभा आयोजिता, यत्र प्रश्नः आसीत् यत् देशस्य समुन्नेता कः। तदा उत्तरम् आगतं यत् जनाः एव देशस्य समुन्नेतारः। एतदर्थम् एव निर्वाचन आयोगस्य स्थापना अद्यैव जाता। तदनन्तरं प्रथमं निर्वाचनम् अपि जातं, यस्मिन् जनाः दूरात् आगत्य मतम् अददुः। बालाः स्मरन्तु, मतदानं केवलम् अधिकारः न, अपि तु देशसेवा अस्ति। बालाः जानन्ति वा तत् निर्वाचनं विश्वस्य पुरतः आदर्शम् उदाहरणम् आसीत्। बालरूप देवानां समुल्लासाय धन्यवादाः भवत्यै। मित्राणि, वसुधैव कुटुम्बकम् इत्येतत् कथनं सार्थकं विश्वगुरु भारतस्य अनुपम संस्कृति ऐक्यभाव कारणेन। तत्सन्दर्भे एकं भारतं श्रेष्ठं भारतम् इति प्रभागे पंजाबी भाषया संवाद कथनाय समुपस्थिता मम सहयोगिनी सुषमा शर्मा। प्रथमं वाक्यमस्ति, आयुर्वेदः प्राचीनतमा भारतीया चिकित्सा पद्धतिः वर्तते। पहला वाक्य है, आयुर्वेद भारत की प्राचीनतम चिकित्सा पद्धति है। पंजाबी में जो पहला वाक्य है, आयुर्वेद भारत की बहुत पुरानी चिकित्सा पद्धति है। दूसरा वाक्य है, आचार्य चरक और सुश्रुत प्रसिद्ध आयुर्वेद के वैद्य थे। संस्कृत भाषायाम् आचार्यौ चरक सुश्रुतौ प्रसिद्धौ आयुर्वेद वैद्यौ आस्ताम्। पंजाबी में जो आचार्य चरक ते सुश्रुत बहुत खास आयुर्वेद ते वैद्य सी। तीसरा वाक्य है, आचार्य सुश्रुत शैल्य चिकित्सा के जनक माने जाते हैं। संस्कृत भाषायाम् आचार्यः सुश्रुतः शैल्य चिकित्सायाः प्रवर्तकः मन्यते। पंजाबी में जो आचार्य सुश्रुत शैल्य चिकित्सा के शुरुआती जानकार माने जाते हैं। धन्यवाद। धन्यवादाः भाषा विवेचानन्दाय भवत्यै। मित्राणि, सम्प्रति एषः कार्यक्रमाङ्कः स्वीय विरमतापथि अग्रेसरति। भवन्तः सर्वे अपि प्रार्थ्यन्ते यत् स्वीय विचाराः sanskritsaaptahiki@gmail.com इत्यत्र निश्चयेन प्रेषणीयाः। अग्रिमे सप्ताहे कार्यक्रमस्य एतस्य नवाङ्केन सह पुनर्मिलिष्यामः। एकवारं पुनः समेभ्यः श्रोतृवर्येभ्यः गणतन्त्रदिवसस्य वसन्तपञ्चमी पर्वणश्च संस्कृत साप्ताहिकी कार्यक्रमदलपक्षतः हार्दाः शुभाशयाः। धन्यवादाः, सादरं प्रणामाः, नमो नमः। जयतु भारतम्, जयतु संस्कृतम्।